ओम नमो भगवते वासुदेवाय। श्री गुरुचरणकमलेभ्यो नमः। अथ एकोनविंशो पारायणः। श्रीशुकोवाच क्रीडासक्तेषु गोपेषु तद्गावो दूरचारिणी स्वैरं चरन्त्यो विविशोस्त्रीणलोभेन गह्वरम् अजागावो महिष्यश्च निर्विशन्त्यो वनाद्वनम् ईशे काटवीं निर्विविशुः क्रन्दन्त्यो दावतर्षितः ते पश्यन्तः पशून् गोपः कृष्णरामादयस्तदा जातानुतापान् विदुर्विचिन्वन्तो गवां गतिम् तृणैस्तत्खुर्दच्छिन्नैर्गोष्पदैरङ्कितैर्गवां मार्गमन्वगमन् सर्वे नष्टा जीव्या विचेतसः मुञ्जाटव्यां भ्रष्टमार्गं क्रन्दमानं स्वगोधनं सम्प्राप्य त्रिषिताः श्रान्तास्ततस्ते सन्न्यवर्तयन् ता आहुता भगवता मेघगम्भीरया गिरा स्वनाम्नां निनदं श्रुत्वा प्रतिनेदुः प्रहर्षिताः ततः समन्ताद् वनधूमकेतुर्यदृच्छयाभूत् क्षयकृद्वनौकसाम् समीरितः सारथिनोर्बणोन्मुखैर्विलेलिहानः स्थिरजङ्गमान् महान् तमापतन्तं पतितो दवाग्निं गोपाश्च गावः प्रसमीक्ष्य भीताः ऊचुश्च कृष्णं सबलं प्रपन्ना यथा हरिं मृत्युभयार्दिता जना कृष्ण कृष्ण महावीर हे रामामितविक्रम दावाग्निना दह्यमानान् प्रपन्नास्त्रातुमर्हता नूनं त्वद्बान्धवा कृष्ण न चार्हन्त्यवसेदितुम् वयं हे सर्वधर्मज्ञा त्वन्नाथास्त्वत्परायणा। श्रीशुकोवाच वचो निशम्य कृपणं बन्धूनां भगवान् हरिः निमीलयत माभीष्टलोचनानीत्यभाषत तथेति मीलिताक्षेषु भगवानग्निमुल्बणम् पीत्वा मुखेन तान् कृच्छ्रात् योगाधीशो व्यमोचयत् ततश्च ते क्षीण्युन्मील्य पुनर्भाण्डीरमापिता निशाम्य विस्मिता आसन्नात्मानं गाश्च मोचिता कृष्णस्य योगवीर्यं तद्योगमायानुभावितम् दावाग्नेरात्मनः क्षेमं वीक्ष्य ते मे निरेमरम् गाः सन्निवर्त्य सायाह्ने सह रामो जनार्दनः वेणुं विरणयन् गोष्ठा मगाद्गोपैरभिष्टुतः गोपीनां परमानन्द आसीत् गोविन्ददर्शने क्षणं युगशतमिव यासां येन विना भवत्। ओम नमो भगवते वासुदेवाय। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे एकोनविंशो पारायणः। श्रीकृष्णार्पणमस्तु।